ॐ श्रीमहादेव नमः षष्ठोऽध्याय धूम्रलोचनवद ऋषुवाच नित्याकर्णवजो देव्या स दूतो समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्या सुरदा स क्रोध प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशु त्वं स्वसैन्यपरिवारिदा ला दुष्टां केशाकर्षणविह्वित्युद्दिवोत्तिष्ठते पर स हन्धव्योरोधर्वा एव वा ऋषिवाच तेनाज्ञप्तस्तदा शीघ्रं स दैत्यो धूम्रलो जन पृथक्षष्ट्यासहस्राणामसराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवी दुहिना जलसंस्थितां जगादोच्चैप्रया मूलं चुम्बनिचुम्बयो न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति तदो बलान्नयाम्यद्य केशाकृष्णविह्वलां तदो बलानयाम्यद्य केशामकृषणविह्वलां देवीवाचां दैत्येश्वरेण प्रहितो बलान्नयसि नयसि मामेवं तदा किं ते करोम्यहं पृषिवाच इत्युक्त सोऽभ्यतावतामसुरौ धूम्रलो ओङ्कारेणैव तं भस्मात् साक्षकरा वर्ष सायगो नादं सुभैरवं पपादासुरसेनायां सिंहो देव्या सुवाहना काञ्चित् करप्रहारेण दैत्यान्यासेन चाबरान् आक्रान्त्या चाधरेणान्यान् जखानसमहासुरान् केषाञ्चित् पाडयामास नखे कोष्ठानि केसरी तथा वरे बभौ च रुदिरं कोष्ठादन्येषां दूतकेसरा क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनादिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनम्

सिंहे च विनिपादिते शीघ्रमागम्यतां बिद्ध्वा गृहीत्वा तामदाम्बिगाम् इति श्रीमार्कण्डयपुराणे सावर्णिके मन्युन्दरे देवी महात्म्ये धूम्रलोचनवधो नाम षष्ठोऽध्याय समाप्तम् ॐ नमः ॐ श्रीमहादेवी नमः सप्तमोऽध्याय चण्डमुण्डासुरवध ऋषि पदास्ते ततो दैत्याश्चण्डमुण्डपुरोगमा चतुरङ्गबलो भेदारप्युद्यतायुधा अहं पूर्वमहं पूर्वमित्येवं युद्धलालसा ग्रहीतुकामास्तां देवीं शूलपट्टसधारिणा निदृशस्ते ततो देवीमिश्रद्धासां व्यवस्थितां सिंहस्योपरिशैलेन्द्रसृङ्गे महती काञ्चने ते दृष्ट्वा तां समादादुमुद्यतं चक्ररुद्युदा

अतिविस्तारवदना जिह्वालनभीषणा नादा नादापूरितदिग्मुखा सा वेगेनाभिवदिता खादयन्ती महासुरान् तैनी तत्र सुरारीणामभक्षयता तद्बलं पार्ष्णिग्राहाङ्गुचग्राह्योधखण्डासमान्वितान् समादायैकहस्तेन मुखे चिक्षे व्यववारणान् तथैव योधं तुरके रतं सारधिना सह निक्षिप्तवक्रे

जग्मुर्विनाशमसुरा दिन्दाग्रा अपि क्षणेन दा। तद्बलं सर्वमसुराणां निबादिता दृष्ट्वा चण्डो अभिरुद्रा वा तां कालिमधिभीषणां शरवर्षै महाभीमै इमाक्षीं तां महासुरा छादयामास चक्रैश्च मुण्डक्षिप्ते सहस्रशा तानि चक्राण्यनेकानि विषमानानि तन्मुखं विपूर्यथार्कबिम्बानि सुबहूनि खनोदरं ततो दुर्दर्श कालिकरा उत्थाय च महासिंहं देवी चण्डमथावद गृहीत्वा चास्य केशेषु शिरस्तेनासिडो अभ्यतावत् तां दृष्ट्वा चण्डं निपातितं तम् अभ्यपादयद्भूमौ सा खड्गाभिहतं हतशेषं ततः सैन्यम् दृष्ट्वा चण्डं निपातितं मुण्डश्च सुमहावीर्यं दिशोभे भेजे भयाधुरं शिरश्चण्डस्य काली च गृहीत्वा मौण्डमेव च प्राहप्रचण्डाट्टः समिश्रमा हे धे चण्डिकां मया मया तवात्रोपहृदौ चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्बं निशुम्बं च हनिष्यसि त्रिशुवाच तवानीदौ तदो दृष्ट्वा चण्डमुण्डो महासुरौ उवाच कालिं कल्याणी ललितं चण्डिगावजा यस्माश्चण्डश्च मुण्डश्च गृहीत्वा त्वमुभागता चामुण्डेति ततो लोके देवी भविष्यसि इति मार्कण्डे पुराणे सावर्णये देवी महात्म्ये चण्डमुण्डासुरवतो नाम सप्तमोऽध्याय समाप्तम् ॐ श्रीमहादेवे नमः ॐ श्रीमहादेवे नमः अष्टमोऽध्याय रक्तबीजपदुवाच चण्डे च निहदे निषदे ಮುಂಡೆಚ್ಚುಲೈಸುರ ತವ ಕೋಪೀನಕ ಅದೇ ಸರ್ವಲೈರ್ದೈತ್ಯ ಷಡಶೀತಿ ಕಂಬೂ ಚೀತಿರ್ಯಾಂತ ಸ್ವಲೈರ್ವೃದ್ಧ ಕೋಡಿವೀರ್ಯಾ ಪಂಚಾಶಸುರೂ ವೈ

सन्निदातमुपसृत्य दैत्यसैन्यश्चतुर्दिशं देवि सिंहस्तदा काळे सरोषे परिवारिदा एतस्मिन्नन्दरे भूव विनाशाय सुरदृशां भावायामरसिंहानाम् अतिवीर्यबलानुदा ग्रम्येश गुहविष्णूनां तथैवेन्द्रस्य शक्त्या शरीरेभ्यो विनिष्क्रम्या कृत्रूपश्चण्डिकां यस्य देवसे ध्वं यदाभूषणवाहनं तद्वदेव हि तश्चिरसुरान् योधुमाय

सा चाह धूम्रजडिलवीशानामबराजिता ऊदत्वं गच्छ भगवान् पार्श्वं निशुम्बयो ब्रूहि शुम्भं निशुम्भं च दानवावदुर्गर्विदौ ये चान्ये दानवास्तत्र युद्धायासमुपस्थिता त्रैलोक्यमिन्द्रो लभतां देवा सन्धुहविर्भज यूयं प्रयादपादानं यदि जीवितुमिश्चिता विलाबले बाददा चेत् भवन्तो युद्धकाङ्क्षिणा तदा गच्छृप्यन्दो मच्छिवा पिशितेन वा यदो निेन तया देव्या शिव स्वयं शिवदूदिलोकेऽस्मिन् साख्यादिमागता ते अपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुर अमषा पूरिता च मुरयदा कात्यायिनी स्थिता तदा प्रथममेवाग्रे शरशक्त्यष्टिवृष्टिभिषुरुद्धां देवी मम रारया साक्षान् गृहीतान् बाणान्

तदा चक्रेण वैष्णवी दैत्यान् दैत्यान्यखानकौमारी तदा शक्त्यादिगोपना दैत्यदानव छतशो दैत्यदानवर्विदारिदभूमौ रुधिरौखप्रवर्षिणा तुण्डप्रहारविध्वस्ता दंष्टाग्रक्षतवक्षसा वाराहमूर्त्या निपतंक्रेण च चा विदारिता नखेर्विदारितांश्चान्यान् भक्ष्यन्दी महासुरान् नारसिंही च चाराचौ नादापूर्णदिगम्बरः ಚಂಡಾಟಹ ಸೈರಸುರೂ ಮಾತೃಗಣಂ ಕ್ರೂಧುರೇ ಪಲಾಯ ದೃಷ್ಟ ದೈತ್ಯನ್ ಮಾತೃಗಣಾರ್ ಕ್ರೋಧೋ ರಕ್ತಬೀಜೋ ಮಹಾಸುರ ಭಾಗ ಮಹಾವೀರಸ್ತೋ ಶುಂಭನ ಶುಂಭ ಕ್ರೋಧವತ್ತ್ರಮ रक्तबिन्दुर्यदा भूमौ पदत्यस्य शरीरतः समुत्पदति मेदिन्यास्तत्प्रमाणो महासुरा युहिते स यदा बाणेरिन्द्रशक्त्या महासुरा तदैश्चन्द्रिसुवज्रेण रक्तमताडयत् कुलिशेनाहतस्याश्च बहु सुश्रावशोणितं समुत्तस्तुततो योधास्तद्रूस्तत्पराक्रमा यावपदिदास्तस्य शरीराद्रक्तबिन्दवा तावन्दपुरुषा जातास्तद्वीरबलविक्रमा ते चाभिस्तत्र पुरुषा रक्तसम्भव समं माधुविदत्युग्रदा पुनश्च वज्रपादेन शिरो यदा ववाहरक्तं पुरुषास्तदो जादासहस्रशा वैष्णवीसमरे चैनं चक्रेणाभिजगानः यदया वैष्णवी वैष्णवीचक्रभिन्नस्य युदरस्रावसम्भव सहस्रशो जगत् व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराहि दासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चाभिकितया दैत्य सर्वा एवाहनप्रदत् मातृकोपसमाविष्टो रक्तबीजो महासुरा तस्य हदस्य बहुधा शक्तिशूलादिभिर्हु पपादयो वैरक्तौ कस्तेन सञ्चदशोऽसुरा तैश्चान्यसुरासुरै सकलं च क यप्तमाफिस तदो देव भयमाचत्मडोत्तमं तदो बवश्य तदो प्रभासिरे अन्योन्यं दिवि दिव्यविमानका न चेद्रस्य संभुवा कवितावा महासुरं न साम्रतां वा जगति रक्तबीजामृदे तान् निशण्णान् सुरान् दृष्टो चण्डिकः प्राह उवाचकालीं चामुण्डे विस्तीर्णावदनं कुरु सत्तुरा मश्चत्रपादसम्पूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दु प्रतीश्च त्वं वक्रेणानेन वेगिता भक्ष्यन्ति चररणे तदुत्पन्नान् महासुरान् एवमे मे षक्षयं क्षीणरक्तो गमिष्यति भक्ष्यमाणस्त्वया चोग्रा न चोत्पश्यन्ति चाबरे इत्युद्धा तां तदो देवी शूलेनाभिजघानतं मुखेन कालिजगृहे रक्तबीजस्य शोणिदम् तदोसा वजखानादा यदया तत्र चण्डिकां न चास्य वेदनां चक्रे यदा पादोऽल्पिकामभि तस्या हतस्य देहात् बहु सुश्रावशोणितं यतस्तवत्रेण चामुण्डा सम्प्रीदिच्छति मुखे समुद्गदाये यस्या त्यक्तपादान्महासुरा तांश्चखादा चामुण्डापबोधस्य च चा शोणितं देवि शूलेन वज्रेण बाणैरसिभिरुष्टिभिः जघानरक्तबीजं तं चामुण्डा बीजचोणितं सपवादमहीपृष्टे शस्त्रशङ्खसमाहता निरक्तश्च महीपाल महासुरा एव मे देशे नीदा रक्तबीजसमुद्भवा रथस्ते हर्षमधुलमवास्त्रदशा नृवा हते मातृगणस्तस्मिन्नर्ताश्रन्मधोद्धता इति श्रीमार्कण्डेयप्राणे सावर्णके मन्यन्ते देवी महात्म्ये रक्तबीजवधो धाम अष्टमोऽध्याय समाप्तम् ॐ